कपालं त्रिशूलं कराभ्यं ददानं पदाम्बोजनं रायकामं ददानम् बलिवर्तमानं सुरानं प्रदानं शिवं शङ्करं शम्भुमीशानमीडे कपालं त्रिशूलं कराभ्यं ददानं पदाम्बोजनं रायकामं ददानम् बलिवर्तमानं सुरानं प्रदानं शिवं शङ्करं शम्भुमीशानमीडे कपालं त्रिशूलं कराभ्यं ददानं पदाम्बोजनं रायकामं ददानम् बलिवर्तमानं सुरानं प्रदानं शिवं शङ्करं शम्भुमीशानमीडे कपालं त्रिशूलं कराभ्यं ददानं पदाम्बोजनं रायकामं ददानम् बलिवर्तमानं सुरानं प्रदानं शिवं शङ्करं शम्भुमीशानमीडे कपालं त्रिशूलं कराभ्यं ददानं पदाम्बोजनं रायकामं ददानम् बलिवर्तमानं सुरानं प्रदानं शिवं शङ्करं शम्भुमीशानमीडे कपालं त्रिशूलं कराभ्यं ददानं पदाम्बोजनं रायकामं ददानम् बलिवर्तमानं सुरानं प्रदानं शिवं शङ्करं शम्भुमीशानमीडे कपालं त्रिशूलं कराभ्यं ददानं पदाम्बोजनं रायकामं ददानम् बलिवर्तमानं सुरानं प्रदानं शिवं शङ्करं शम्भुमीशानमीडे कपालं त्रिशूलं कराभ्यं ददानं पदाम्बोजनं रायकामं ददानम् बलिवर्तमानं सुरानं प्रदानं शिवं शङ्करं शम्भुमीशानमीडे कपालं त्रिशूलं कराभ्यं ददानं पदाम्बोजनं रायकामं ददानम् बलिवर्तमानं सुरानं प्रदानं शिवं शङ्करं शम्भुमीशानमीडे कपालं त्रिशूलं कराभ्यं ददानं पदाम्बोजनं रायकामं ददानम् बलिवर्तमानं सुरानं प्रदानं शिवं शङ्करं शम्भुमीशानमीडे कपालं त्रिशूलं कराभ्यं ददानं पदाम्बोजनं रायकामं ददानम् बलिवर्तमानं सुरानं प्रदानं शिवं शङ्करं शम्भुमीशानमीडे कपालं त्रिशूलं कराभ्यं ददानं पदाम्बोजनं रायकामं ददानम् बलिवर्तमानं सुरानं प्रदानं शिवं शङ्करं शम्भुमीशानमीडे।